कुचेलनामा भवतः सतीर्थ्यतां गतः ससान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमीगृहाश्रमे समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे बत वृत्तिलब्धये रमापतिः किं न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पटान्ते पृथुकानुपायनं गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैब्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्दनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादतः प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं नन्वियतेति सम्भ्रमाद् रमा किलोपेत्यकरं रुरोदते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बतापरेन्द्रुद्रविणं विनाययौ विचित्ररूपस्तव कल्वनुग्रहः यदि ह्ययाजिष्यमदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नदिः पुनः क्रमादपश्यन्मणिदीप्रमालयम् किं मार्गविभ्रंश इति भ्रमञ्चणं गृहं प्रविष्टः सददर्शवल्लभां सखीपरीतां मणिहेमभूषितां बुबोधजत्वल्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेव मा पूरितभक्तवाञ्छितो मरुत्पुराधीशहरस्व मे गदान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन्नमस्ते नारायण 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 नारायण